दिव्यमिमान्तनो त्वरिताञ्जनगुं समिमान्दधातो विश्वे देवासयमादयन्तामो प्रतिष्ठामध्याय नमः ॐ अवोगने समिधा जनानां रतिरेवमिवायते मुखा सम्मायुवायुप्रवयामुद्यानाः प्रभानवः स्रदेनागमख्यां श्रुते स्वाहा ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं मा कविगुं सम्राजमयञ्जनानामासन्नाभद्रं जनयन्त देवाः सिकायोषका ॐ वर्माणि ते वर्मणज्जादयामि सोमस्वाराजामृतेनानुवसं मा उरोर्वरीयं वरुणसे कृणोतु जयन्तन्त्वानुदेवा मदन्तु कवचाय ॐ विश्वचक्षुरुतं विश्वतो मुखो विश्वतो बाहुरुतं विश्वस्पादं बाहुव्यं नमति सम्पदत्रैर्द्या वा भूमि जनयन् देव एकः ॐ मानसोगे तनये मान आयुगिमानो गोहुमानो स्वे गुरेरिका मानो वीरान्द्रभामिनो बधीरे अर्कमन्तः सदविद्वाहवा महेश्वराय पराध्यानम् ॐ ध्याये नित्यं महेशं रजतगिरिं चारुचन्द्रावदंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा वीर्यस्तं प्रसन्नं पद्मासीनं समन्तास्तुतममरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् ॐ कालहर कष्टहर दुःखहर हरिहर सर्वपापहरो हर हर महादेव शम्भो बोलो मामनि महादेव की जय। मातरं पुरः पितरं च प्रयन् स्वाहा हरिः ॐ मङ्गलानन्द्वा गणपतिगुं हवामहे प्रियानन्द्वा प्रियपतिगुं हवामहे निधीनन्द्वा निधिपतिगुं हवामहे वसो ममाहमजानि गर्भधमा त्वमजासि गर्भधं मा गायत्रे त्रिशुभजगत्यानुष्टुपङ्क्त्या सह प्रियसुनया गगुप्सो जिह्वे सम्यन्तु त्वाद्विपदा च चतुपदा त्रिपदा च चतुर्पदा विच्छन्दा च सचन्दाः सुचे सम्यन्तु मा सस्तोमाः सचन्दसावृतः सप्रमालिकयः सुतदैव्याः पूर्वेकं बन्धमनुदुष्यधीना अन्यवाले वीरेर्भ्यो नरस्मिन्ना ॐ जजागतो दूरमुदैति दैवं ददु सुतधिगमदैवैते दूरङ्गमं ज्योतिकं ज्योतिरेकं तन्मे मनः शिवसङ्गममस्तु जेन कर्मण्यपदो मलिगिणो जने गृह्णवन्ति विदते कुदीराः जदपूर्वं जगमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतज्योतिरन्तरमृतं प्रजासो स्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भव्यपरिगृहीतममृतेन सर्वं माजेन जगसायते तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्निर्जः सामजो गुङ्गिस्मिन् प्रतिष्ठिता रतनाभाविवाराः यस्मिंश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिर्वाणि भजन्मनुज्ञाने नीयते भेषुभिर्वाजिन इव प्रतिष्ठाञ्जतजिरञ्जवितं तन्मे मनः शिवसङ्कल्पमस्तु हरि ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादो सभूमिगुं सर्वदुष्टवाय
सने अवेदतो विराट जायत विराजो अधिपूरुगा सजातो अध्यर्जत पश्चातो मिमतो पुरः तस्मादिन्या सर्वभूतः समृतं मृगदाज्यं पशोदाशने वायुव्यानारण्या ग्राम्याश्च ये तस्मादिन्या सर्वभूतरिचः सामानि जगनिरे चन्दा गुंसि जगनिरे तस्माद्यज तस्मादजायत तस्मादजायन्त जे केचो भयादतः गावो अजगनिरे तस्माज्जाता अजावयः तञ्जनम्बरैर्योजन् पुरुगञ्जातमग्रतः तेन देवा अयजन्त साध्यारिकयच्चये यत्पुरुषं व्यदतो गदिधाव्यकल्पयन्नामुखं किं स्यासेत् किं बाहो किमोरो मादा उच्यते ब्राह्मणो समुखमासीत् बाहो राजन्यः कृतः ऊरो तदस्य पृथिव्यागुंसूत्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासेदन्तरिक्षगुं शिशुनोऽन्यो समवर्तता पृथिव्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन्नादिपुरुषेण विघादेवाजिनमदन्वद वसन्तो स्यासेदाज्यं ग्रीकमैत्मः सरधवे सत्रास्यासन्वरिधस्त्रे ततसमिधः कृतः देवाजग्निनं धन्वाना अवतरन् पुरुषं वसुमाविश्रेरश्रमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहरागं महिमानः सचन्द्रस्रपूर्वे साध्याः सन्ति देवाः अद्भ्यः समृद्धः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वचाभिदधद्रूपमेति तन्मनुष्य देवत्वमाजानं करे वेदाहमेदं पुरुषं महान्तमाद्यवर्णं तमसः परस्तातः तमेव विद्वादिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपुष्यन्ति धीरास्तस्मिन् हतसुभुवनानि समाजो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुजं ब्रह्मञ्जनयन्तो देवा अग्रे तद्ब्रुवन्न स्वैवं ब्राह्मणो विद्यास्य देवा सन्वसे श्रेष्ठते लक्ष्मीश्च पुण्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमुद्विनं व्याप्तं मायिकाणं मयिकाण सर्वलोकमयिकाण हरि ओं मा आसोदिदानं मृगवो न भीमो घना घना चोबलशर्गणीनं मा संग्रन्दनो निमिषये कवीरः सदगुंसेन अजस्ताकमिन्द्रः संग्रन्दनेन निमिषेण जिष्णुराजुत्कारेण दुश्रवणेन दुष्णुनाथदिन्द्रेण जयत तत्साध्वाञ्जुतो नरैकुहतेन विश्वासैकुहते सरिगङ्गे विभसे सत्पुरुषासयुध इन्द्रो गणेन सद्गुंसजयसो धन्वा प्रदेशा विरस्ता बृहस्पते परिधीया रथेन रक्षोहाद्रामपवादमानः प्रभञ्जन्सेनाः प्रमृडो जुधा जयन् स्वागमेत्यवितारथानं बलविज्ञाय सविरः प्रवीरः सस्मान्वाजी सहमानउग्रः अभिवीरो अभिसुवासहो जयत्रमिन्द्ररथमातिश गोविदा गोत्रभिदं गोविदं प्रभावं जयन्तं प्रविणन्तमोजसा इव गुंसजाता अनुवीरध्वमिन्द्र गुंसखायो अनुसगुंग्रभ्वम्मा अभिगोत्राणि सहसागामानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः पृतनागाढयोस्माकगुंसेन अवतु प्रयसो इन्द्र आसन्नेता बृहस्पतिर्दक्षिणाग्नः पुर एतु सोमः देवसेनानामभिभञ्जते रञ्जयन्तीनां मरुतो जन्तुरम्मा इन्द्रस्य विष्णुवरुणस्य राज्ञ आदित्यानां मरुता गुंसब्रह्मा महामनसां भुवनस्य वानाङ्गो गोदेवानां जयतामुदधाता उदरगयमघवन्नायुधानि सुध्वनां मामकानां मनागुंसे उत्कृत्रान्वाजिनां वाजिनां जुलधानां जयता जन्तुभोगाः अस्माकमिन्द्रः समृते कुध्वजे कुस्माकञ्जायि गवसा जयन्तु अस्माकं वीरा उदरे भवन्तु स्माकुदेव अवताः वेगो अमेघाञ्चितं
प्रतिलोभयन्ति प्रियाणाङ्गान्यपवेपरे अविप्रेहिर्दासुसोकैरन्धेनामित्रास्तमसा सचन्तं वा अवसुषा परापद सर्गे ब्रह्मसगुं स्थिते गच्छामित्रान् प्रवधि स्वमामेकाङ्गं जनोचिका प्रेता जयता नर इन्द्रो वा सर्मयुजतो ग्रावा सन्धु वा हवो नाद्रिया जता सदा असौ जासेना मरुतः परेखामव्येति न ओजसा स्वधमानादाङ्गो हततमसा पुरतेन यथामि अन्यो मन्यन्न जानन्नाग्रबाणाः संवदन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदिते सर्मजचतु स्वाहा सर्मजचतु वर्माणिते वर्मणाख्यादयामि सोमस्वाराजामृतेनानुवसम्मा पुरबलियो वरुणसे खेणोतु जयन्तन्वानुदेवा मदन्तु हरि ओं मा बृहस्पतिवतु सौम्यं मध्वायुर्दधजनपदामयुतं वाचज्योतो जो अविरचत्मना प्रजाः पुपोगपुरुधा विराजते उद्यञ्जातभेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं वाचेना पावकचक्षसा भुरण्यं तञ्जना मरुतं अरुणपुष्यते दैव्यावतजो आगतगुं रथेन सूर्यध्वजां मध्वाजनगुं नमञ्जातेदं प्रणतायं वेन चित्रं देवानां मार्गं प्रणता पूर्वदा विश्वदे मधा ज्येष्ठदा तिम्बरैकदं द्रविदं मा प्रतीचीनं वृजनन्दो हसे धुनिमा सुञ्जयन्तमनुया सुमदसे अयं वेनश्चोदयत् कृष्णगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममपाकुसङ्गमे सौर्यस्य सोन्नविभ्रामतिभिरिहन्ति चित्रं देवानामुदगाधने कञ्चक्षुर्मृतस्य वरुणस्याग्नेः अप्राया वा पृथिवी अन्तरिक्षगुं सूर्यात्मा जगतस्तुकशा आनयिनाभिर्विदते सुसस्रिविश्वानरः सविता देव एतो अपि यथा जुवानो मत्सदानो विश्वं जगदभिपृथिवे मणिका जगद्यक्षवृद्धहन्मुदगा अभिसूर्या सर्वं तदिन्द्रदेवसे तरणं विश्वधरे सदो ज्योतिर्गृधस्य सूर्या विश्वमाभासिरोचनं तत्सूर्यस्य देवद्वन्दन् महित्वं मुद्या कर्तोर्विदतगुं सञ्जभार जतेदयुक्तहरितः सदस्ताजातरात्रि वासुतनुते सिंहस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं गृणुते द्योरूपसे अनन्तमन्यदुषस्य वाजः गृणमन्यधरितः सम्भरन्ते ब्रह्मासे सूर्यवरादित्यमहासे महस्ते सतो महिमा वनयते तादेव महासे वर्तोर्यस्रवसा महासे इन्द्रादेव महासे मन्नः देवानामसुजः पुरोहितो विभ्योतिरदाभ्यं श्रायन्दैव सूर्यं विश्वेन्द्रस्य भक्षता वसो निजाते जनमान ओजसा प्रतिभागन्नदीधिमा धिया देवा उदिता सूर्यस्य निरगुंहसः प्रीता निरवद्याता तन्नो मित्रो वरुणो मामहन्तामदिति सिन्धो पृथिवी उदद्योः आकृष्णेन रजसा व्रतमानो निवेशयन्नमृतं मृत्यञ्जयेन सविता रथेना देवो जातिभुवनानि पुष्यन्न हरि ओं मा भूर्भुवः स्वः नमस्ते रुद्रमन्यवहुतोदैकवे नमः बाहुव्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी दयानसन्वासन्तमया गिरिसन्ताभिजाकसी याभिगुं गिरिसन्तसे विवर्गस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसे पुरुषं जगतो शिवेन वचसात्मा गिरिसाक्षापदामसे यथा नः सर्वमि जगदैष्मगुं सुमना असदा अद्यवो जदधिवक्ता प्रथमो दैव्यो विगगायुश्च सर्वाञ्जं भयं सर्वाश्च जातु धन्यो धराचिः पराशुभ असौ च ताम्रो अरुणौ तम्रो सुमङ्गलः जय जय नगुं रुद्रा अभितो सहस्रशो वैखाङ्गेणीमहे असौ जो वसपतिनीलग्रीव विलोहिता उतैनं गोपादुसन्नुदहार्जः सदितो मृडयासिनः नमोऽस्तु नीलग्रीवाय सान्द्राख्याय मीढुके अधो जयसितमानो हन्ति वियोगरन्नमः प्रमुञ्चधन्वनसमुभयोराख्योर्जम्बाजासते हस्तैकमः पराता भगवो भवाभिद्यन्तनो गपतिनो विशल्यो माणवा उदा
जायिकवा पुरुषनिखङ्गति जाते बभूवते धनो तयास्मान् विश्वतस्वमया परिभुजा परिते धन्वनो हे तिरस्मान् प्रेणकृतस्वतः अतो जयकुदिस्तवारे अस्मान्निधे अवद्र्य धनुष्वकुं सहस्राक्षसते बुधे निशीर्षसल्यानामुखा शिवो नः सुमना भव नमस्त आयुधाय नाथताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौ चन्दमुतमानौ गिरं मानौ पदे वितरं मोदमातरं मानः प्रिया तन्वोर्द्ररीर्घा मानसो केतनये मानः युक्तिमानो गोकुमानो अस्वे कुरीर्घा मानो वीरानुद्रभामिनो पदीर्हविवन्दः सदमिद्वाहवामहे नमो हिरण्यवाहवे सेनान्येति सञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सकपिञ्जराय ऋभिगेमते पदीनां पतये नमो नमो हरिकेशायो भवेदिने पुष्टानां पतये नमो नमो बभृताय व्याधिने नानां पतये नमो नमो भवस्य हित्यै जगतां पतये नमो नमो रुद्राय तदायिने क्षेत्राणां पतये नमो नमः सूताय हन्यै वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्दये वायुसुताय गदीनां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमो चैर्घोषाय ग्रन्थयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सामानाय व्याधिनां पतये नमो नमो निखङ्गिणे ककुभाय सेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो भञ्जते परिभञ्जते सायूनां पतये नमो नमो निखङ्गिणै बुधिमते तस्कराणां पतये नमो नमः दृगाय वियोजिघागुंसुद्रोमसृणानां पतये नमो नमो शिवद्भ्यो नगञ्जर्भ्यो विगृन्दानां पतये नमः नमो श्रीगिणे गिरिचराय कुरुञ्जानां पतये नमो नमः इकुमभ्यो धन्वाय विष्णवो नमो नमः आतन्वाने प्रतिददाने विष्णवो नमो नमः आयुष्भ्यो सुविष्णवो नमो नमो विश्रेभ्यो विद्युत्सवो नमो नमः स्वभ्यो जागृतविष्णवो नमो नमः शयानेभ्य आसीने विष्णवो नमो नमः तिष्ठभ्यो धामविष्णवो नमो नमः सभाभ्यः सभापति विष्णवो नमो नमो स्वेभ्यो स्वपति विष्णवो नमो नमः अभ्यादिनेभ्यो विविधयन्ते विष्णवो नमो नमः उगणात्रिकुङ्गते विष्णवो नमो नमो गणेभ्यो गणपति विष्णवो नमो नमो व्रातेभ्यो व्रातपति विष्णवो नमो नमो कृषेभ्यो कृषपति विष्णवो नमो नमो विरूपेभ्यो विश्वरूपे विष्णवो नमो नमः सेनाभ्यः सेनानि विष्णवो नमो नमो रथिभ्यो अरथे विष्णवो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतु विष्णवो नमो नमो महद्भ्यो अर्भके विष्णवो नमः नमः तच्छद्भ्यो रथकारे विष्णवो नमो नमः कुलालेभ्यः कर्मारे विष्णवो नमो नमो निगादेभ्यः पुञ्जते विष्णवो नमो नमः स्वर्भ्यो मृगविष्णवो नमो नमः गुह्यात्मपति विष्णवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च विमकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च श्रीविष्टाय च नमो मेरुचमाय च कुमते च नमो अर्धवाय च वामनाय च नमो बृहते च परिकीयसे च नमो वृद्धाय च समृद्धे च नमो ज्ञाय च प्रथमाय च नमः सवे चाधिराय च नमः सेभ्याय च सेभ्याय च नमः उर्म्याय च वस्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च गणेशाय च नमः पूर्वजाय च वरजाय च नमो प्रियमाय च बगल्भाय च नमो जघन्याय च पुत्र्याय च नमः सोभ्याय च प्रतिसृजाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमो उर्वज्याय च कल्याय च नमो वन्याय च कस्याय च नमः श्रवाय च प्रतिश्रवाय च नमः सुखेनाय च सुरधाय च नमः सूराय च मभेदिने च नमो बिल्मिने च कवचिने च नमो भर्मिणे च वरुदिने च नमः श्रुताय
सुदर्शनाय च सुदसेनाय च नमो दुन्द्व्याय च अनन्याय च नमो निष्कवे च प्रभृताय च नमो निगङ्गिणे च बुद्धिमते च नमो शीघ्रे कवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च बुद्ध्याय च नमः गाढ्याय च निप्याय च नमः कुल्याय च सस्याय च नमो नादेयाय च वैसन्ताय च नमः गोप्याय च वृयाय च नमो वेद्याय च द्वियाय च नमो मेघ्याय च विद्याय च नमो वर्ग्याय च वृयाय च नमो वात्याय च रेभ्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च रुडाय च नमः संगवे च वसुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मस्कराय च नमः शिवाय च शिवधराय च नमः वार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः सप्याय च भेण्याय च नमः सिगद्याय च प्रवाच्याय च नमः किकुंसिलाय च क्षयणाय च नमः कपर्दिने च पुलसाय च नमः हिरण्याय च प्रभृत्याय च नमः भृत्याय च गोज्याय च नमः सल्प्याय च गेज्याय च नमो हृज्याय च निवेक्ष्याय च नमः गाढ्याय च गवरेशाय च नमः सुव्याय च हर्ज्याय च नमः पागुसव्याय च रस्याय च नमो लोभ्याय चोलव्याय च नमः ऊर्व्याय च सूर्व्याय च नमः वर्णाय च वर्णसदाय च नमः गुरमाणाय च विघ्नते च नमः आगिरते च प्रगिरते च नमः निपुकृभ्यो धनुकृतश्च वो नमो नमो वागिरिभ्यो देवानागुरुदयेभ्यो नमो विष्णुतेभ्यो नमो विष्णुतेभ्यो नमः आनिरेभ्यः द्रावे अंधस्वते दरिद्रनीललोहिता सम्रजानं मेघं वसो नमः भेमारो मोचनः किञ्चन ममता इमारुद्राय तवसे कमदिने केद्वीराय प्रवरामहे मते जदा समसतिपदे चतुपदे विश्वं पुष्टङ्ग्रामे अस्मिन्नरातुरं जाते रुद्रशिवा तनोः शिवा विश्वाहा भेखजी शिवा रुद्रशे खजी दयानो मृडजीवसे परिणो रुद्रस्य हे त्रिवेणगुपरिवे कस्यदुर्मतिरगायो अवस्थिरामगौद्रसनुक्रमेण वस्तोकाय तनयाय मृडामेरुतमसिवतमसिवो नः सुमना भवान् परमे च आयुधन्निधाय कृतिं वसानाजरविनागं विव्रतागहि विकीर्तविलोहितनमसे अस्तु भगवः जाते साग्रगुं हेतयोन्यमस्वन्निव बन्धुदाः साग्राणि दासयो बाहुस्तव हेतयः दासामि सानो भगवः पराचीनामुखाग्रदे असङ्ख्याता सहस्राणि चे रुद्रा अधिभूम्यम्मा ते खागुंसासयो जने वधन्वानि तन्मसे अस्मिन् वाद्यर्णवेन्तरिक्षे भवा अधिते खागुंसासयो जने वधन्वानि तन्मसे नीलग्रीवाः श्रीखण्डाधिवकुमुद्रा उपस्थिताः ते खागुंसासयो जने वधन्वानि तन्मसे नीलग्रीवाः श्रीखण्डाः सर्वा अधक्षमाचराः ते खागुंसासयो जने वधन्वानि तन्मसे जे वृक्षे कुसुमिञ्जरा नीलग्रीवा विलोहिताः जने वधन्वानि तन्मसे जे भूतानामधिपतयो विसिगासः कपतिनः ते खागुंसासयो जने वधन्वानि तन्मसे जे वृक्षेण वृथा आयुषः ते खागुंसासयो जने वधन्वानि तन्मसे जे तीर्थानि प्रचरन्ति श्रीगास्तानि खङ्गिणः ते खागुंसासयो जने वधन्वानि तन्मसे वेन्ने कुविदयन्ति पात्रे कुपिवतो जनान्न ते खागुंसासयो जने वधन्वानि तन्मसे जयेतावन्दश्च भूया गुंसश्च दिशो द्राविदशिरे ते खागुंसासयो जने वधन्वानि तन्मसे नमोऽस्तु रुद्रेभ्यो जयदिविजयगाम्बरिकमिकवः तेभ्यो दश प्राचीर्दशदक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वा तेभ्यो नमोऽस्तु तेनो वन्दु तेनो मृडयन्तु ते जन्तिमोचनो द्वेषितमे कञ्जं वेदमः नमोऽस्तु रुद्रेभ्यो
चेन्तरिक्षे चेकाम्बादैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो असुधेनो बन्धुधेनो मृडयन्तु ते चन्द्रिमोजशनो तेजिनमेघं जम्भेदुन्महानमो सुरुद्रेभ्यो ये पृथिव्यां ये कामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो असुधेनो बन्धुधेनो मृडयन्तु ते चन्द्रिमोजशनो तेजिनमेघं जम्भेदुन्महा हरि ओं मा वयगुं सोमव्रते तव मनसनो भुविरतः प्रजावन्तः सचे महि एकते रुद्रभागः सहस्राम्बिकया संयुगसुवा एकते रुद्रभागः मुसे पशुः अवर्द्रमधीमशवदेवं त्र्यम्बकं वाजधानो वस्यस्कर्यधानः श्रेयस्कर्यधानोऽभ्यवसाय यात वेगजमसि वेगजङ्गवे स्वाय पुरुषाय वेगजं मा सुखं मेघाय मेघ्यै त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जयामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनादितोर्मुक्षीयमामुतः एतते रुद्रावसन्तेन परो भूयवतो देहे अवदतन्वामिनागावसः कृतिवासा अयिगुं सन्नः शिवोति त्रायुगं जमदनेः कश्यपस्यत्रायुगं वाजदेवे गुरायुगं धन्नो असुत्रायुगं मा शिवो नाम सुवलिते नमसे अस्तु मामाहिकुं निवतयाम्यायुगेनाध्याय प्रजननाय राय स्वोगाय सुप्रजास्वाय सुभिक्षाय हरि ओं मा उरस्य भीमशवान्तचतुरिचा समास्या भीमवाच्यतिशिवः स्वाहा अग्निगुं हृदयेनासनिगुं हृदयाग्नेन पशुपतिं कृतहृदयेन भवन् जग्ना सर्वं मधुसाभ्यामेधानं मन्युना महादेवमन्तः वासवेनो ग्रं देवं परिशुना वसिष्ठनो सिंहे निकोस्याभ्यं मा उग्रं लोहितेन मृगं सौप्रजेन रुद्रं दौर्प्रजेनेन्द्रं प्रकीडेन मरुतो बलेन साध्यं प्रमुदा